वदामि संस्कृतं तथा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्ति समन्वितम्। हरिः ओम्। येनाक्षर समाम्नाय मथिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अस्य समासवर्गस्य अस्मिन् प्रकरणे वयम् इदानीं गतदिवसे वयं यत् पठितवन्तः ततः वयम् अग्रे गच्छामः। समासः इति द्वयोः पदयोर्मध्ये भवति। तत्र पूर्वपदम् इति भवति, उत्तरपदम् इति भवति। पूर्वपदस्यापि नियमाः सामान्यनियमाः सन्ति, विशेषनियमाः सन्ति। उत्तरपदस्यापि सामान्यनियमाः सन्ति, विशेषनियमाः सन्ति। तर्हि उत्तरपदस्य विशेष सामान्यनियमानां पर्यन्तं प्रतिपादनम् अभवत्। विशेषनियमानां केषाञ्चन नियमानां वयं तत्र चिन्तनम् आरब्धवन्तः। तत्र विशेषनियमानां तत्र बहुव्रीहि समासस्य विशेषनियमानां तत्र चिन्तनं चलति स्म। ततः अद्य अस्माभिः अग्रे गन्तव्यम् अस्ति। अहं स्क्रीन् शेर् करिष्यामि। एवमस्ति, तत्र पादशब्दः इति पर्यन्तम् अस्माभिः चर्चा कृता अस्ति। पादशब्दपर्यन्तं चर्चा कृता अस्ति। पादशब्दस्य यदा एवं नियमः तत्र एवमस्ति। एकक्षणम्। पादशब्दः, पादशब्दस्य संख्या पूर्वस्य सुपूर्वस्य च पादशब्दस्य अकारस्य लोपः भवति इति संख्यासु पूर्वस्य इति सूत्रम् अस्माभिः दृष्टं। तावत्पर्यन्तं वयं चर्चां कृतवन्तः। तदनन्तरं तत्र द्वौ पादौ यस्य सः इति द्विपात्, शोभनौ पादौ यस्य सः सुपात् इति उदाहरणानि अपि वयं दृष्टवन्तः। तावत्पर्यन्तम् अस्माकं चिन्तनं जातं। तदग्रे पुनः अस्माभिः गन्तव्यम् अस्ति। अग्रिमः विषयः तत्र यदा पश्यतु, समासे यदि उत्तरपदं बहुव्रीहिसमासे, समासः बहुव्रीहिसमासः विशेषतया ध्यानं देयं। तत्र बहुव्रीहिसमासे ईकारान्तः ऊकारान्तः ऋकारान्तः च शब्दः, तेषां विषये नियमः एवमस्ति, विशेषनियमः। के ईकारान्तः ऊकारान्तः ऋकारान्तः तदनन्तरम् एते शब्दाः, एतेषां विषये अयं नियमः अस्ति। किं भवति इति पश्यतु। ईकारान्तस्त्रीलिङ्गः, ऊकारान्तस्त्रीलिङ्गः, ऋकारान्तश्च शब्दः। तत्र किं भवति, बहुव्रीहौ अन्ते श्रूयमाणः कप् प्रत्ययं प्राप्नोति इति अस्ति। तत्र नद्युरुतश्च इति सूत्रमस्ति। तत्र सूत्रस्य मुद्रणं किञ्चित् दोषः जातः। तत्र सूत्रं नद्युरुतश्च इति सूत्रमस्ति, नियमः एवमस्ति। भवन्तः अनन्तरं तद् द्रष्टुं शक्नुवन्ति। एकक्षणं, तस्य मुद्रणमेव किञ्चित् कष्टं भवति। एकक्षणं। नद्यऋतश्च इति अस्ति, नद्य ऋ इति एवमस्ति। एवं सूत्रमस्ति तस्य, नद्यऋतश्च
इति सूत्रमस्ति। तद् तेन सूत्रेण तत्र किं भवति, कप् प्रत्ययः भवति। कप् इति एकः प्रत्ययः भवति। कप् प्रत्यये तत्र एवं भवति। तत्र पश्यतु, कप् प्रत्यये क इति भवति। तत्र क इति भवति। तत्र तीर्णा नदी येन सह इति तीर्णनदीकः इति भवति। कारणं तत्र ईकारान्तः शब्दः अन्ते अस्ति। अनन्तरं स्त्रीलिङ्गशब्दः, नदी इति स्त्रीलिङ्गशब्दः, ईकारान्तशब्दः, नदी इति स्त्रीलिङ्गशब्दः, तर्हि तीर्णनदीकः इति तस्य किं भवति, समासः भवति। समासे अन्ते कप् इति प्रत्ययः भवति। कप् प्रत्ययः भवति। कप् प्रत्यये पकारस्य लोपः भवति। कप् प्रत्ययः तद्धितप्रत्ययः अस्ति मूलतः। तद्धितप्रत्ययः अस्ति इति कृत्वा तस्य ककारस्य लोपः न भवति। तस्मात् तीर्णा नदी, अन्यथा प्रत्यये आदौ यः ककारः भवति तस्य लोपः भवति सामान्यतः। तत्र कश्चन नियमः अस्ति, लशक्व तद्धिते इति। तीर्णा नदी येन सह इति तीर्णनदीकः इति प्रयोगः भवति। नदी इति ईकारान्तशब्दस्य उदाहरणमेतत्। अनन्तरं पश्यतु, दृष्टा वधूः येन सह, ऊकारान्तस्त्रीलिङ्गशब्दः अन्ते, उत्तरपदम् ऊकारान्त स्त्रीलिङ्गशब्दः। तत्र कथं भवति, दृष्टा वधूः येन सह इति दृष्टवधूकः इति नियमः। तत्र कप्रत्ययः भवति चेत् दृष्टवधूकः इति भवति। तत्र ऋकारान्तशब्दः अस्ति, मातृशब्दः, माता, मातृशब्दः। नदी माता यस्य सह, नदी माता यस्य सह, तत्र उत्तरपदमस्ति माता, तत्र ऋकारान्तशब्दः सः, मातृ इति ऋकारान्तशब्दः। तर्हि तत्रापि कप् प्रत्ययः भवति। नदीमातृकः देशः, नदीमातृकः कस्यचित् देशस्य विशेषणमस्ति। नदीमातृकः, तस्मिन् देशे ये निवसन्ति ते सर्वे नदीं मातरमिव पश्यन्ति इति। नदीमाता यस्य सः, तादृशः देशः नदीमातृकः इति तस्य एवम् उदाहरणमस्ति। एवं तत्र द्वित्राणि उदाहरणानि तत्र दत्तानि सन्ति। अर्थात् बहुव्रीहिसमासे उत्तरपदं, बहुव्रीहिसमासस्य उत्तरपदं यदि ईकारान्तः, ऊकारान्तः, ऋकारान्तः च शब्दः भवति चेत् तत्र अन्ते श्रूयमाणः कप् प्रत्ययं प्राप्नोति इति अस्ति। तर्हि एवं रूपाणि भवन्ति। तीर्णा नदी इति एतानि उदाहरणानि सन्ति। अन्यत् इदानीं वैशिष्ट्यमस्ति, तत्र शिष्टाः शब्दाः इति दत्तमस्ति। यदि तत्र कश्चन एवं नियमः अस्ति, केचन अन्ये शब्दाः सन्ति पूर्वोक्तेभ्यः। कारणं वयं गतवर्गात् आरभ्य यदा धर्मशब्दः, धनुशब्दः, जायाशब्दः, अनन्तरं गन्धशब्दः, पादशब्दः, एतत् सर्वं वयं दृष्टवन्तः। तर्हि पूर्वोक्तेभ्यः शब्देभ्यः भिन्नाः शब्दाः समानाधिकरण बहुव्रीहौ अन्ते श्रूयमाणाः विकल्पेन कप् प्रत्ययं प्राप्नुवन्ति इति उक्तम्। अर्थात् पूर्वोक्तशब्दानां विषये अयं नियमः न, तान् विहाय। अर्थात् वयं गतवर्गे अद्य इदानीं पर्यन्तं यान् शब्दान् वयं पठितवन्तः, तान् शब्दान् विहाय समानाधिकरण बहुव्रीहौ, समानाधिकरण इति भवन्तः जानन्ति, यत्र यदा शब्दद्वयमपि समानविभक्तिकं भवति तदेव समानाधिकरण बहुव्रीहि इति। यदा व्यतिकरण बहुव्रीहि इति अस्ति, इदानीं समानाधिकरण बहुव्रीहि विषयः चलति। यदा वयं वदामः न, पीतम् अम्बरं यस्य सः पीताम्बरः, तत्र समानाधिकरणमस्ति। अतः पीतमपि समानम्, अम्बरमिति समानमस्ति। तत्र विकल्पेन कप् प्रत्ययं भवति इति। विकल्पेन कप् प्रत्ययं भवति। शेषाद् विभाषा इति सूत्रं तद् भवन्तः द्रष्टुं शक्नुवन्ति। शेषाद् विभाषा इति तस्य व्याकरणनियमः। एवमस्ति। तत्र पश्यतु, उदाहरणाय अपरम् एकं शब्दं स्वीकुर्मः वयं। पश्यतु, कठोरं चेतः यस्य सः इति तत्र समासः।
कठोरं चेतः यस्य सः इति समासः। तस्य समासः भवति चेत् किं भवति पश्यतु, कठोरचेताः इत्यपि रूपं भवति, कठोरचेतस्कः इत्यपि रूपं भवति, रूपद्वयं तत्र भवति। यदि कप् प्रत्ययः भवति, चेतः इति चेतस् इति शब्दः, चेतः चेतसि चेतांसि इति सिद्धरूपं सकारान्तशब्दः नपुंसकलिङ्गं। तर्हि तत्र चेतस् इति भवति, तस्मात् कप् प्रत्ययः भवति चेत् चेताः चेतस्कः इति भवति। कप् प्रत्ययः यदि न भवति तर्हि कठोरचेताः इति रूपं भवति। अर्थात् तत्र रूपद्वयं, कठोरचेतस्कः इत्यपि रूपं भवति, कठोरचेताः इत्यपि रूपं भवति। सामान्यतः चेतस्कः इति कप् प्रत्ययरूपाणां रूपस्य प्रयोगः न्यूनः दृश्यते, सामान्यरूपं तु सर्वत्र भवति, अधिकतया प्रयोगे तथैव अस्ति। इदानीम् अग्रे गच्छामः। वयम् अग्रे अपरम् एकं शब्दं पश्यामः, आकारान्तः गोशब्दः च इति अस्ति। तत्र आकारान्तः गोशब्दश्च अर्थात् आकारान्त स्त्रीलिङ्गशब्दः, अनन्तरं गोशब्दः। बहुव्रीहौ अन्ते श्रूयमाणः किं भवति, ह्रस्वः भवति इति अस्ति, ह्रस्वः भवति इति अस्ति। गोशब्दः तत्र संशयः भवति, अरे गोशब्दः कथं ह्रस्वः भवति इति। गोशब्दः एवमस्ति, गोशब्दस्य ह्रस्वः इति साक्षात् नास्ति, परन्तु तत्र एवम् अस्ति, तस्य पूर्वभागं स्वीकृत्य ह्रस्वं करोति। पूर्वभागमिति ओ शब्दस्य उत्तरभागं स्वीकृत्य, ओ शब्दस्य तु अ प्लस् उ ओ अस्ति, तर्हि तस्य ह्रस्वरूपेण उ इति स्वीकरोति। तर्हि गोशब्दस्य ह्रस्वः इति गु इति कल्पना अस्ति, एवं तत्र प्रयोगः भवति। आकारान्त स्त्रीलिङ्गशब्दः अनन्तरं गोशब्दः च बहुव्रीहौ अन्ते श्रूयमाणः ह्रस्वः भवति इति अस्ति। कप् प्रत्यये परे तु आकारान्तः स्त्रीलिङ्गः विकल्पेन ह्रस्वो भवति। यदि कप् प्रत्ययः परे अस्ति चेत् विकल्पेन ह्रस्वः भवति, रूपद्वयं भवति इत्यर्थः। तत्रापि कश्चन नियमः अस्ति, ह्रस्वनियमः अस्ति, गोस्त्रियोरुपसर्जनस्य इति एकं सूत्रं। तदनन्तरम् आपो अन्यतरस्याम्, अहं सूत्रविवरणं न करिष्यामि, भवन्तः नोट् कृत्वा स्थापयन्तु, अनन्तरम् अष्टाध्यायी मध्ये द्रष्टुं शक्नुवन्ति। तत्र एवमस्ति, गोस्त्रियोरुपसर्जनस्य इति एकं सूत्रमस्ति, तदनन्तरं पुनः इदमपि एकं सूत्रमस्ति, आपो अन्यतरस्याम् इति अपरम् एकं सूत्रमस्ति। तर्हि अत्र पश्यतु कथं भवति इति। आकारान्त स्त्रीलिङ्गशब्दस्य उदाहरणं पश्यामः। पश्यतु, अत्र समासः बहुव्रीहिसमासः, उत्तरपदम् आकारान्त स्त्रीलिङ्गशब्दः। अधीता विद्या, अधीता विद्या येन सह इति अस्ति। अधीता विद्या येन सह इत्यस्य समासः भवति चेत् विद्या इत्यस्य आकारान्त स्त्रीलिङ्गशब्दस्य ह्रस्वः भवति, अधीत विद्यः इति भवति। अधीत विद्यः इति एकं रूपं भवति। इति एकं रूपं। तत्र किं भवति, प्रथमनियमः, अर्थात् आकारान्त स्त्रीलिङ्गशब्दः समासस्य अन्ते भवति, तत्र स्त्रीलिङ्गशब्दः बहुव्रीहिसमासस्य अन्ते भवति चेत् ह्रस्वः भवति इति। विद्या इति ह्रस्वः भूतः, अधीत विद्यः इति एकः विषयः। द्वितीयः विषयः, कप् प्रत्ययः भवति। कप् प्रत्ययः भवति चेत् विकल्पेन ह्रस्वः भवति इति उक्तम्। कप् प्रत्ययः भवति चेत् विकल्पेन ह्रस्वः भवति चेत् तत्र किं भवति, तत्र विद्यकः इत्यपि रूपं भवति, विद्याकः इत्यपि रूपं भवति। पश्यतु, तत्र उदाहरणद्वयम्। अधीत विद्याकः अर्थात् वैकल्पिक ह्रस्वः, अधीत अधीत विद्यकः। दीर्घः भवति चेत् अधीत विद्याकः इति रूपं भवति। अर्थात् उभयता इत्युक्ते तस्मिन् विषये रूपत्रयं भवति। पश्यतु, अधीता विद्या येन सह इत्यत्र अधीत विद्यः इत्यपि रूपं भवति, अनन्तरम् अधीत विद्याकः इत्यपि रूपं भवति, अधीत विद्यकः इत्यपि रूपं भवति। तत्र नियमः एकं तु साक्षात् ह्रस्वः, द्वितीयं तु कप् प्रत्ययः परे भवति चेत् विकल्पेन ह्रस्वः।
तर्हि एवं रूपत्रयं तत्र भवति। अधीतविद्यः इति रूपं प्रसिद्धं। तत्तु वयं प्रयोगे सामान्यतः अधीतविद्यं विद्यः इति, परन्तु अन्यानि अपि रूपाणि सन्ति इति अस्माभिः अवगन्तव्यम्। अग्रे पुनः तत्र एवमस्ति, द्वन्द्वसमासस्य नियमाः इति अग्रिमः विषयः। क्षम्यताम्, अत्र गोशब्दस्य विषयेपि पश्यतु। तत्र गोशब्दस्य विषये एवमस्ति, गोशब्दः चित्राः गावः यस्य सः इति तत्र विग्रहवाक्यं। चित्राः गावः यस्य सः, गोपः इत्यर्थे अस्ति विचित्रवर्णानां गावः यस्य समीपमस्ति सः चित्रगु। तत्र पश्यतु, अन्तिमः शब्दः गोशब्दः, गावः इति गोशब्दः मूलतः, प्रातिपदिकं गो। तर्हि गोशब्दस्य ह्रस्वः भवति। ह्रस्वः भवति चेत् किं भवति, तत्र चित्रगु, तत्पूर्वमपि अहम् उक्तवान्, ओकारस्य ह्रस्वः इति उकारः इति कल्पना। साक्षात् ओकारस्य ह्रस्वः तु नास्ति एव, ओकारः दीर्घः प्लुतः च, परन्तु यत्र ह्रस्वनिर्देशः भवति तत्र ओकारस्य आंशिकरूपेण उकारः अस्ति इति कृत्वा तम् आंशिकम् उकारं स्वीकृत्य तत्र किं क्रियते, तत्र एतत् भवति इत्युक्ते ह्रस्वः इति ह्रस्वनिर्देशः भवति इति तत्र एवं तत्र प्रयोगः भवति। चित्रगुः इति तत्र समस्तरूपं भवति। अग्रे वयं गच्छामः। तत्र इदानीं द्वन्द्वसमासस्य तत्र कथं भवति, विशेषनियमाः सामान्यनियमाः इति द्वन्द्वसमासस्य नियमाः कथं भवति इति पश्यामः। द्वन्द्वसमासं तु वयं जानीमः, उभयपदार्थप्रधानः, तत्पूर्वमेव अस्माभिः चर्चितं। यदा पश्यतु, अत्र चवर्गाद्यन्तः इति भवति। चवर्गाद्यन्तः इत्युक्ते समाहारद्वन्द्वे अन्ते श्रूयमाणाः चवर्गान्तः, दकारान्तः, षकारान्तः, हकारान्तः च टच् प्रत्ययं प्राप्नुवन्ति इति तत्र सूत्रमस्ति। तत्र द्वन्द्वाच्युदश हान्तात् समाहारे इति तत्र सूत्रमस्ति। द्वन्द्वाच्युदश हान्तात् समाहारे इति तत्र सूत्रम्। एतस्य नियमानुसारं समाहारद्वन्द्वः यत्र भवति तत्र अन्ते यः वर्णः भवति, उत्तरपदं यद् भवति तस्य अन्ते चवर्गस्य कोऽपि वर्णः, चवर्गस्य वर्णः, अन्यथा द वर्णः दकारान्तः, अन्यथा षकारान्तः, अन्यथा हकारान्तः, यदि एवं भवति चेत् तत्र अन्ते एकः समासान्तप्रत्ययः भवति, टच्। टच् इति समासान्तप्रत्ययः भवति। टच् इति प्रत्ययं प्राप्नोति इत्युक्ते अकारः भवति। टच् प्रत्यय अनुबन्धलोपे अकारः भवति। टच् इति प्रत्ययः टच् इति अस्ति चेदपि तत्र वर्णः तु कः वर्णः अवशिष्येत, तत्र अकारः अवशिष्येत। अकारः भवति, तत्र एवम् अस्ति, तत्र अकारः भवति। तर्हि पश्यतु कथं तत्र एकं कानिचन उदाहरणानि वयं पश्यामः। तत्र पश्यतु, तत्र वाक्च त्वक्च अनयोः समाहारः। वाक्च त्वक्च अनयोः समाहारः। तत्र पश्यतु किं भवति इति पश्यतु। त्वक् इति अस्ति खलु, त्वच इति मूलशब्दः, त्वच इति चकारान्तशब्दः। त्वक् इति मूलतः किं भवति, चकारान्तशब्दः। त्वक् इति त्वच इति त्वक् त्वचौ त्वचः, त्वक् त्वचौ त्वचः। तर्हि अयं शब्दः त्वक् इति मूलतः चकारान्तशब्दः, तर्हि त्वच इति भवति। तर्हि वाक् अनन्तरं त्वच प्लस् किं भवति, अकारः भवति, टच् प्रत्ययः भवति। तर्हि वाक् त्वच इति भवति। समाहारद्वन्द्वः नपुंसकलिङ्गे भवति, तस्मात् वाक् त्वचम् इति तत्र रूपं भवति। तत्र टच् प्रत्ययान्तः शब्दः वाक् त्वचम् इति। एतदस्ति चवर्गान्तस्य उदाहरणमस्ति। तत्र चवर्गस्य अन्यदेकम् उदाहरणं तत्र दर्शयति, जकारान्तः।
वणिक् पश्यतु अत्र क्षत्रियाश्च वणिजश्च एतेषां समाहारः। तत्र वणिजः इति उत्तरपदम्। वणिजः इत्यस्य प्रातिपदिकं नाम वणिज् इति प्रातिपदिकं। जकारान्तशब्दः वणिज् सिद्धरूपम् एवं भवति वणिक् वणिक् वणिजौ वणिजः इति सिद्धरूपम्। तत्र जकारान्तः शब्दः। तर्हि तत्रापि एवं चवर्गः अस्ति खलु, जकारान्तः इति चवर्गः अस्ति। चवर्गः अस्ति इति कृत्वा अत्रापि एवमेव नियमः भवति। तत्र कथं भवति, वणिज इति शब्दः जकारान्तः, तस्मात् टच् प्रत्ययः इत्युक्ते अकारः भवति। तर्हि क्षत्रिय वणिज इति भवति, तस्मात् पुनः सुप्रत्ययादिकं भूत्वा क्षत्रिय वणिजम् इति रूपं भवति। तत्रापि एवं अन्यदा क्षत्रिय वणिज इत्येव भवति। तत्र टच् प्रत्ययः भवति इति कृत्वा क्षत्रिय वणिज इति अकारान्तः भवति। दकारान्तस्य उदाहरणं वदति। तत्र दकारान्तस्य उदाहरणमस्ति सम्पच्च विपच्च अनयोः समाहारः। सम्पच्च विपच्च अनयोः समाहारः। तत्र कथमस्ति, सम्प विपद विपद इति दकारान्तशब्दः, उत्तरपदं विपद विपद विपदौ विपतः इति दकारान्तशब्दः। तर्हि सम्पत् अनन्तरं विपद इति दकारान्तः, तस्मात् दकारान्तशब्दात् टच् प्रत्ययः अकारः। तर्हि सम्पत् विपदम् इति रूपं भवति। सम्पत् विपदम् इति तत्र प्रयोगः भवति। सम्पत् विपदम् इति तत्र एक उदाहरणं, दकारान्तस्य उदाहरणम्। अग्रे किमस्ति, षकारः न, त्विष त्विष इति। त्विट् तुषौ तुषः इति सिद्धरूपं। त्विट् इति प्रथमा एकवचनस्य रूपमस्ति। वाक्च त्विट् च अनयोः समाहारः इति अस्ति। तत्र किं भवति, वाक्च त्विट् च अनयोः समाहारः वाक्त्विट् इति अस्ति। तत्र एकक्षणं, वाक्त्विषम् इति भवति। अर्थात् मूलशब्दः तत्र अस्ति, त्विष इति अस्ति। तेन कारणेन तत्र तस्मात् पुनः एतद् भवति त्विष इति शब्दः। त्विष इति भवति चेत् तस्मात् दीप्ति इत्यर्थे भवति। त्विट् इति शब्दः दीप्त्यर्थे भवति। वाचः वाक्, भवन्तः जानन्ति, त्विट् इति प्रकाशः दीप्तिः इत्यर्थः। वाक्त्विषम् इति अस्ति। तत्र षकारान्तशब्दः, षकारान्तशब्दात् अकारः भवति, टच् भवति। तर्हि वाक्त्विषम् इति तत्र भवति। अनन्तरं तत्र अपरमेकम् उदाहरणं पश्यतु। तत्र एवमस्ति, अपरम् एतदेवम् अस्ति, छत्रं च उपानच्च अनयोः समाहारः। छत्रं च उपानत् च अनयोः समाहारः छत्रोपानहम् इति अस्ति। छत्रोपानहम्, उपानत् उपानहौ उपानहः इति हकारान्तशब्दः। अयं शब्दः उत्तरपदं हकारान्तशब्दः। छत्रं च उपानच्च अनयोः समाहारः छत्रोपानहम् इति भवति। तत्रापि टच् प्रत्ययः भवति। एवं चवर्गान्तः, दकारान्तः, षकारान्तः, हकारान्तः एतेषाम् उदाहरणानि तत्र दत्तानि सन्ति। एतत् द्वन्द्वसमासस्य एवं नियमः भवति। द्वन्द्वसमासस्य नियमाः एतावन्तः एव सन्ति। तर्हि अग्रे गच्छामः। अव्ययीभावस्य नियमाः। अव्ययीभावस्य एवं नियमाः भवन्ति। के नियमाः भवन्ति? तत्र अव्ययीभावः एव बहवः तत्र भिन्न तत्र प्रभेदाः सन्ति इति वयं जानीमः। तत्र केचन नियमाः तत्र दर्शिताः उत्तरपदे। अव्ययीभावे अन्ते श्रूयमाणः अकारान्तः
आकारान्तो वा शब्दः अकारान्त नपुंसकस्य एकवचनमिव भवति। किमस्ति? अव्ययीभावसमासः, तस्य उत्तरपदं तत्र अकारान्तः वा आकारान्तो वा शब्दः भवति। तस्य प्रयोगे तु अकारान्त नपुंसकस्य एकवचनम् इव भवति। वनम् इत्यादिवत्। यदा उदाहरणाय पश्यतु, कृष्णस्य समीपं, कृष्णस्य समीपं, तत्र कृष्ण इति शब्दः अस्ति, अकारान्त शब्दः अस्ति। उपकृष्णम् इति भवति तत्र। यदा अकारान्त नपुंसकस्य एकवचनमिव, यदा वनशब्दः वनम् इव, कृष्णशब्दः उपकृष्णम् इति भवति। अकारान्त नपुंसकस्य एव वचनं भवति। पश्यतु, शाला इति अस्ति, शालायाः समीपम्, उत्तरपदमस्ति शाला। उत्तरपदं शाला इति आकारान्तशब्दः अस्ति। शाला इति आकारान्तशब्दः अस्ति। तत्रापि एवमेव भवति। अकारान्त नपुंसकस्य, तत्र आकारान्तशब्दः अस्ति चेदपि तस्य आकारस्य लोपः भवति। तत्र उपशालम् इति भवति। उपशालम् इति तत्र नियमः भवति। उपशालम् इति अकारान्त पुल्लिङ्ग नपुंसकलिङ्गस्य इव भवति। एतत् पश्यतु कथं भवति इति। इकारान्तशब्दः, ईकारान्तो वा शब्दः वारिशब्दस्य एकवचनमिव भवति। वारिशब्दः नपुंसकलिङ्गशब्दः, वारि वारिणी वारीणि इति सिद्धरूपं, तस्य एकवचनमिव भवति इति भवति। इकारान्तः ईकारान्तो वा भवति। पश्यतु, शक्ति इति शब्दः, शक्ति इति इकारान्तः शब्दः उत्तरपदं। शक्तिम् अनतिक्रम्य यथाशक्ति, शक्तिम् अनतिक्रम्य इति यथाशक्ति इति विग्रहः इति समस्तपदं। तत्र वारी इव भवति, यथाशक्ति इति भवति। तत्र एतस्य लोपः भवति, प्रत्ययस्य लोपः भवति सुप्रत्ययस्य, यथाशक्ति इति भवति। पश्यतु, कन्याकुमारी इति शब्दः आकन्याकुमार्याः, आकन्याकुमार्याः इति विग्रहवाक्यम्। उत्तरपदमस्ति कन्याकुमारी इति ईकारान्तः शब्दः। परन्तु यदा समासः भवति, अव्ययीभावसमासः भवति, वारिशब्द इव भवति, ह्रस्वः भवति, आकन्याकुमारी इति तत्र नियमः भवति। एवम् अन्यानि उदाहरणानि द्रष्टव्यानि। उकारान्तशब्दः, ऊकारान्तशब्दः, ओकारान्तः, औकारान्तः, एतेषां समस्तपदम् अव्ययीभावे मधुशब्दस्य एकवचनमिव भवति। मधुशब्दस्य एकवचनं, मधु, मधुनि, मधु, मधूनि इति सिद्धरूपं भवति तत्र नपुंसकलिङ्गे एव। पश्यामः उदाहरणानि। वस्तूनाम् अभावः निर्वस्तु, वस्तूनाम् अभावः निर्वस्तु इति अस्ति। अत्र उत्तरपदमस्ति वस्तु इति उकारान्तशब्दः। तर्हि समासः भवति, समासोत्तरं निर्वस्तु इति भवति। तत्र निर्वस्तु इति तस्य प्रयोगः भवति। तदनन्तरं पुनः अग्रिमः शब्दः अस्ति, पश्यतु, ऊकारान्तशब्दः। ऊकारान्तशब्दः वधू वधू प्रति इति अस्ति। वधू वधू प्रति, प्रतिवधू इति भवति। अत्रापि मधुशब्द इव ह्रस्वः उकारः भवति। प्रतिवधू इति अस्ति। ओकारान्तशब्दः अव्ययीभावः गोः समीपं, गोः समीपं। तत्र गोः समीपम् इत्यत्र पश्यतु, गो इति ओकारान्तः, तस्य ह्रस्वः भवति, तर्हि तत्र उपगु इति भवति, मधुशब्दस्य एव अस्ति। उपगु इति भवति। ऋकारान्तशब्दः ऋकारान्त नपुंसकस्य एकवचनमिव भवति। सर्वोऽपि तत्र एवमस्ति, अव्ययीभावः अव्ययं भवति
तदपि वयं पूर्वं पठितवन्तः कारणं यदा वयं समासविवरणं दृष्टवन्तः तत्र मया एतत् प्रतिपादितमस्ति सर्वोऽपि अव्ययीभावः किं भवति इति अव्ययं भवति इति तत्र ऋकारान्तशब्दः यदा उदाहरणाय कार्यकर्तारं कार्यकर्तारं प्रति प्रति कार्यकर्तृ इति भवति कार्यकर्तारं कार्यकर्तारं प्रति इति तस्य समासः भवति चेत् प्रति कार्यकर्तृ इति भवति ऋकारान्तशब्दः ऋकारान्तशब्दः च ऋकारान्तनपुंसकस्य एकवचनमिव भवति प्रति कार्यकर्तृ इत्येव भवति एवं तस्य नियमः तत्र केवलम् एकः नियमः तत्र अस्ति उपरि उपगु इत्यत्र तत्रैव स्टार् मार्क् दत्तमस्ति तस्य आयती गवम् इति एकम् उदाहरणमस्ति आयती गवम् इति एकः समस्तशब्दः तत्र केवलं निपातनात् तत्र आकारान्तः भवति आयती गवम् इति शब्दे तत्र आकारान्तः भवति कारणं विशेषनियमः तत्र निपातनम् अस्ति तत्र किञ्चित् लिङ्गविषये तत्र प्रतिपादयति अग्रे तत्र एकम् इतोपि उदाहरणमासीत् तद् अत्र मुद्रणेन आगतम् अव्ययीभावे अन्ते श्रूयमाणः अन्नन्तः अनन्तरं टच् प्रत्ययं प्राप्नोति इति अस्ति आत्मनि इति अध्यात्मम् इति एकम् उदाहरणं पुस्तके अस्ति भवतां तद् मुद्रणे तु न आगतं कुत्रचित् अस्तु नाम चिन्ता नास्ति तदेकम् उदाहरणं तत्र अस्ति भवन्तः द्रष्टुं शक्नुवन्ति इदानीं वयं समासविषये तत्र लिङ्गानां निर्णयः कथं भवति कस्मिन् लिङ्गे समस्तपदं भवति इति विषयेपि कुत्रचित् केचन विशेषनियमाः सन्ति तत् किञ्चित् पश्यामः अर्थात् तत्र एवम् अस्ति लिङ्गानुसरणम् इति विषयः तत्र प्रमुखाः नियमाः अत्र उल्लिखिताः सन्ति अन्ये नियमाः अपि सन्ति परन्तु अपवादाः अपि भवन्ति केचन नियमाः सामान्यनियमाः अत्र प्रतिपादिताः सन्ति कारणं सर्वेषां विवरणम् इति तु सम्भवः नास्ति तदर्थं सिद्धान्तकौमुदी एव अध्येतव्या अस्ति पश्यतु इतरेतरद्वन्द्वस्य तत्पुरुषस्य च उत्तरपदस्य यद्लिङ्गं तद्भवति इति अस्ति अर्थात् परवद्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रमस्ति तत्र परवद्लिङ्गं द्वन्द्वतत्पुरुषयोः इति तत्र कश्चन नियमः किमस्ति इतरेतरद्वन्द्वः अनन्तरं तत्पुरुषः एतयोः द्वयोः उत्तरपदस्य यद्लिङ्गं तद्भवति यदा उदाहरणाय पश्यतु तत्र वृषभश्च महिषी च वृषभमहिष्यौ इति भवति अत्र पश्यतु वृषभः इति पुल्लिङ्गशब्दः अनन्तरं महिषी इति स्त्रीलिङ्गशब्दः तर्हि समासः भवति चेत् समस्तशब्दः कस्मिन् लिङ्गे भवति इति प्रश्नः उत्तरम् अत्र इतरेतरद्वन्द्वः चेत् तत्र द्वितीयं यत् पदमस्ति तस्यैव लिङ्गं भवति उत्तरपदं यदस्ति तस्य लिङ्गं भवति तत्र स्त्रीलिङ्गं भवति इत्यर्थः वृषभमहिष्यौ इति एवम् अपरं पश्यतु अर्धं विरामस्य तत्रापि एवमस्ति विरामः इति पुल्लिङ्गशब्दः तस्मात् पुल्लिङ्गशब्दः भवति अर्धविरामः इति तत्र उत्तरपदस्य यद् लिङ्गं भवति तदाधारेण भवति इत्यर्थः समाहारद्वन्द्वः द्विगुः च नपुंसकं भवति समाहारद्वन्द्वसमासः अनन्तरं द्विगुसमासः एतयोः समस्तपदं नपुंसकलिङ्गे भवति स नपुंसकम् इति तत्र नियमः उदाहरणाय पाणी च पादौ च एतेषां समाहारः तत्र पश्यतु तत्र समाहारद्वन्द्वः पाणी च पादौ च एतेषां समाहारः पाणिपादम् इति भवति पाणिपादम् इति प्रथमम् उदाहरणं द्विगुसमासः पञ्चानां गवां समाहारः इति तत्र
किमस्ति द्विगुसमासः भवति। द्विगुसमासः भवति चेत् तत्र पञ्चगवम् इति नपुंसकलिङ्गे भवति तद्रूपं। पञ्चानां गवां समाहारः पञ्चगवम् इति भवति। तत्र उभयत्रापि नपुंसकलिङ्गं भवति। अकारान्त उत्तरपदः द्विगुः स्त्रीलिङ्गः। ईकारान्तश्च अत्र किं किमस्ति अकारान्त उत्तरपदः द्विगुः अनन्तरं स्त्रीलिङ्गः ईकारान्तश्च इति तत्र एवमस्ति। तत्र कश्चन नियमः एवमस्ति, अर्थात् आकारान्तस्य उत्तर महान् कोलाहलः। कृपया म्यूट करो दो, कस्य ध्वनिः आयाति? अकारान्त उत्तरपदः द्विगुः कथं भवति? स्त्रीलिङ्गः ईकारान्तश्च भवति इति उक्तं तत्र। पश्यतु, तत्र पञ्चपात्रं त्रिभुवनं चतुर्युगम् इत्यत्र अयं नियमः नास्ति। एतान् शब्दान् त्यक्त्वा किं किमस्ति? पञ्चानां तत्र पञ्चपात्राणां समाहारः। तर्हि तत्र पञ्चपात्रम् इत्येव भवति। तत्र अयम् ईकारान्तः न भवति, स्त्रीलिङ्गः अपि न भवति। त्रयाणां भुवनानां समाहारः त्रिभुवनम् इत्येव भवति। तत्रापि ईकारान्तः स्त्रीलिङ्गः न भवति। चतुर्णां युगानां समाहारः चतुर्युगम् इति भवति। तत्रापि विशेषनियमः, तत्रापि अयं नियमः नास्ति। अन्यत्र सर्वत्र अकारान्त उत्तरपदः द्विगुः स्त्रीलिङ्गः, स्त्रीलिङ्गे तु किं भवति? तत्र ईकारान्तः भवति। यदा उदाहरणाय पश्यतु, त्रयाणां लोकानां समाहारः, त्रयाणां लोकानां समाहारः द्विगुसमासः अकारान्त उत्तरपदः। लोक इति अकारान्त उत्तरपदः। तर्हि त्रयाणां लोकानां समाहारः त्रिलोकी इति भवति। त्रिलोकी इति तत्र एवमस्ति। बहुव्रीहिः तु तत्र किं भवति? त्रिलिङ्गकः भवति। इत्युक्ते बहुव्रीहिसमासस्य तत्र विशेषानुसारं तस्य भेदः भवति, विशेषानुसारं लिङ्गभेदः भवति। यदा उदाहरणं पश्यतु, प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः। अत्र ग्रामः इत्यस्य विशेषणं तत्। तेन कारणेन ग्रामः इति पुल्लिङ्गे प्राप्तोदकः ग्रामः। प्राप्तम् उदकं यां सा नगरी इति विशेष्यं। तर्हि प्राप्तोदगा नगरी इति भवति। नगरम् इति नपुंसकलिङ्गे भवति चेत् तत्र किं भवति? प्राप्तम् उदकं यत् तत् प्राप्तोदकं नगरम् इति अस्ति। तत्र प्राप्तोदकं नगरं, प्राप्तम् उदकं यत् तत् प्राप्तोदकं नगरम्। एवं प्राप्तम् उदकं यं सः प्राप्तोदकः इति पुल्लिङ्गे, प्राप्तम् उदकं यं सा प्राप्तोदका इति स्त्रीलिङ्गे, प्राप्तम् उदकं यत् तत् इति प्राप्तोदकम् इति तत्र किं भवति? नपुंसकलिङ्गे च तत्र रूपाणि भवति। अव्ययीभावः सर्वोऽपि अव्ययं भवति, तद्वयं जानीमः। कारणम् इदानीं तृतीयवारम् एतद् विवरणं दत्तं। शक्तिम् अनतिक्रम्य इति, यथाशक्ति इति तदपि उक्तं तत्र। एवं तत्र एतस्य उत्तरपदस्य नियमाः अनन्तरं लिङ्गानुसरणम् एवं भवति। सामान्यनियमाः अत्र उक्ताः सन्ति, विशेषनियमाः तु सन्ति, कुत्रचित् अपवादाः अपि सन्ति, परन्तु सामान्यतः एवं भवति। अश्विनी किमपि भवती प्रष्टुम् इच्छति वा?
भवती वारं वारं हैंड रेज करोति। पृच्छतु। आं महोदय, अत्र अकारान्तात् उत्तरपदः द्विगु स्त्रीलिङ्गः इकारान्तश्च भवति। अत्र महोदय सूत्रः अस्ति वा किमपि? किमिति? यदि अकारान्त तत्र उत्तरपदः समासः द्विगुः स्त्रीलिङ्गः भवति समासः, ईकारान्तश्च भवति। अत्र किमपि सूत्रमस्ति वा महोदय? सूत्रमस्ति, सूत्रं तु अस्ति एव, एकं सूत्रं नास्ति, द्वित्राणि सूत्राणि सन्ति। कारणं तत्र विशेषनियमाः भवति खलु, पञ्चपात्रं त्रिभुवनं चतुर्युगम् इत्यस्यापि अस्ति, सूत्रं तु अस्ति एव। तद् भवती सिद्धान्तकौमुद्याः तत्र द्विगुसमासम् एकवारं पश्यतु, तत्र द्वित्राणि सूत्राणि सन्ति। आं महोदय। एकक्षणम्, इदानीम् एतावत्पर्यन्तं सः विषयः अत्र समाप्तः। इदानीम् एवम्, इदानीम् इतः वयम् अग्रे गच्छामः। इदानीम् एतस्य किञ्चित् सङ्ग्रहः एवं भवति, अर्थात् समासे नियमाः कथं भवन्ति इत्यस्य केचन सामान्य यदा पूर्णविषयस्य एकवारं वयम् अत्र सङ्ग्रहणं कुर्मः। तदेव एष सङ्ग्रहः। एतावत्पर्यन्तम् अस्माभिः चर्चितानां विषयाणां कश्चन सङ्ग्रहरूपेण अत्र प्रतिपाद्यते। तदनन्तरम् अस्माभिः समासभेदविस्तरः इति विषयः स्वीकरणीयः अस्ति। तत्र भिन्नानां समासानां विषये इतोपि चर्चाः भवन्ति। तद् वयं पश्यामः। इदानीम् एषः सङ्ग्रहः इति वस्तुतः अयं विषयः पुनस्मारणमस्ति, कारणं पूर्वम् उक्तमस्ति सर्वं, तत्सर्वम् अत्र पुनरेकवारम् एक सारांशरूपेण उपसंहारः तत्र क्रियते। तत्र एवमस्ति, पूर्वपदे स्मरणीयाः विषयाः। तत्र पूर्वपदे स्मरणीयाः के विषयाः भवन्ति इति पश्यामः। तत्र सामान्यनियमाः, पूर्वपदे स्मरणीयाः सामान्यनियमाः। यथा समासः भवति, समासोत्तरं पूर्वपदे किं किं भवति इत्यस्य सामान्यनियमाः तत्र वयं जानीमः। तत्र प्रथमः विषयः अस्ति सन्धिः। द्वितीय तत्र उदाहरणमस्ति, पश्यतु। अत्र भगवत् अत्र एक शब्दस्य मुद्रणदोषः जातः। भगवदनुग्रहः इति अस्ति, भगवत अनुग्रहः इति अस्ति। तर्हि तत्र एवं भवति, पश्य, भगवत् अनुग्रहः इत्यत्र सन्धिः भवति, भगवदनुग्रहः इति तत्र भवति। कुत्रचित् द्वितीयः विषयः एतदपि वयं जानीमः, नकारलोपः भवति। यदि पूर्वपदं यदि नकारान्तशब्दः अस्ति चेत् तस्य लोपः भवति। यदा उदाहरणं राजपुरुषः, राज्ञः पुरुषः, राजपुरुषः, तत्र राजन् इति नकारान्तशब्दः भवति, तस्य नकारस्य लोपः भवति, राजपुरुषः इति भवति। तर्हि नकारलोपः इति सामान्यनियमः। नञः नलोपः वयं जानीमः, एतदपि वयं पूर्वं दृष्टवन्तः। यदा न धर्मः अधर्मः, तत्र न इत्यस्य लोपः भवति, नञ् इति तत्र अस्ति, नञ् इत्यस्य नकारस्य लोपः भवति, तर्हि अकारः भवति। अधर्मः, नञः नलोपः। नुडागमः इति चतुर्थः विषयः। नुडागमः इति वयं जानीमः, यदा नञ् भवति तदनन्तरं स्वरेण यदि उत्तरपदस्य आरम्भः भवति चेत् तत्र नुट् इति आगमः भवति। यदा न ईश्वरः अनीश्वरः, न ईश्वरः अनीश्वरः इति रूपं भवति। एतदपि मया पूर्वं प्रतिपादितमस्ति। तेन कारणेन इदानीम् अत्र विस्तरेण एतद् वक्तव्यं नास्ति। वयम् एतद् द्वित्रिवारम् एतं विषयं चर्चितवन्तः। केचन विशेषनियमाः सन्ति, विशेषनियमान् अपि वयं पश्यामः। तत्र अस्ति पूर्वपदस्य पुंवद्भावः भवति। यदि पूर्वशब्दः यदि स्त्रीलिङ्ग इव भवति, तस्य पुंवत् पुल्लिङ्गवत् भवति। तत् यदा उदाहरणं तत्र कर्मधारयः समानाधिकरणबहुव्रीहिः च, कर्मधारयसमासेपि एवं भवति, अनन्तरं समानाधिकरणबहुव्रीहि समासेपि एवं भवति। किं
पूर्वपदस्य पुंवद्भावः भवति। उदाहरणाय पश्यतु, तत्र उदाहरणाय तत्र दत्तं स्यात्, दीर्घरज्जुः स्थितप्रज्ञः इति अस्ति। तत्र एवमस्ति पुंवद्भावः इति। तत्र कथमस्ति पश्यतु, तत्र दीर्घरज्जुः इति भवति खलु, दीर्घारज्जुः इति भवति। तर्हि तत्र दीर्घारज्जुः अस्ति चेदपि तत्र किं भवति, दीर्घ इति ह्रस्वः भवति, कारण रज्जुः इति स्त्रीलिङ्गशब्दः, तस्य विशेषणमस्ति दीर्घा। तर्हि दीर्घा इति स्त्रीलिङ्गशब्दः, तत्र किं भवति, पुंवद्भावः भवति। दीर्घा इत्यस्य पुंवद्भावे दीर्घ इति भवति, ह्रस्वः भवति, दीर्घरज्जुः। एवमेवम् अपरमपि, स्थिता प्रज्ञा यस्य सः, स्थिता प्रज्ञा यस्य सः इति, स्थिता इति समानाधिकरण बहुव्रीहि समासः, स्थिता इति आकारः, आकारान्तः स्त्रीलिङ्गशब्दः स्थिता इति, तस्य पुंवद्भावः भवति स्थितप्रज्ञः इति भवति। तत्र एतत् पूर्वपदस्य एकः विषयः। अपरः विषयः अस्ति, महत् शब्दस्य आत्वं भवति। महत् इत्यस्य स्थाने, तकारस्य स्थाने आकारः भवति, आकारः भवति। तत्र आकारः भवति चेत् किम् अस्ति तत्र, पश्यतु, यदा महादेवः, कर्मधारयः समानाधिकरण बहुव्रीहि, उभयत्रापि अयं नियमः अस्ति। महान् देवः, महान् च असौ देवः महादेवः, तर्हि तत्र किं भवति, महादेवः इति महत् इति शब्दः तस्य आकारान्तः भवति, महत् इत्यस्य महा इति भवति। एवमेवं समानाधिकरण महती सेना इत्यत्र महत् शब्दः मूलशब्दः, तस्यापि आत्वं भवति, महासेनः इति भवति, समानाधिकरण बहुव्रीहि। आनङ् भवति, द्वन्द्वसमासे आनङ् भवति, आनङ् इति आदेशः भवति। तत्र ऋकारान्तशब्दः, यथा पश्यतु, मातापितरौ पितृशब्दः, तस्मात् आनङ् भूत्वा मातापितरौ इति भवति, पितापुत्रौ इति भवति। तत्र ऋकारान्तशब्दः, तस्मात् आनङ्। एतद् विस्तरेण मया प्रतिपादितं पूर्वं, भवन्तः मम पूर्ववर्गान् यदि एकवारं पश्यति तद् द्रष्टुं शक्नुवन्ति। तत्र दीर्घः, कुत्र दीर्घः भवति, कर्मव्यतिहार बहुव्रीहि। वयं जानीमः, मुष्टि मुष्टि इत्यादि उदाहरणानि सन्ति। तत्र तत्र दीर्घः भवति, मुष्टि इति ह्रस्वः, अनन्तरं परन्तु तत्र दीर्घः भवति, कर्मव्यतिहार बहुव्रीहिः इति उच्यते। मुष्टि मुष्टि इति भवति। तत्र उत्तरपदे विषयाः के स्मरणीयाः सन्ति इति तत्र उच्यते। तत्र सामान्यनियमाः भवन्ति। एवं सामान्यनियमाः, तत्र पश्यतु, यदा पथिन् इति शब्दः, पथिन् इति शब्दः एकैकत्र भेदः भवति। यदा पथिन् इत्यत्र प्रत्ययः भवति अ, अन्तः अकारान्तः भवति। तर्हि कर्मधारये, कर्मधारय समासः एवं भवति, दीर्घपथः इति भवति, दीर्घः पन्थाः इति दीर्घपथः इति भवति। तत्र पथिन् इति शब्दस्य अकारान्तः भवति। एवमेवम् अकारान्तः बहुव्रीहि, तत्र किं भवति, रम्यपथः इति भवति, रम्यपथः, रम्यः पन्थाः यस्य सः इति तत्र ग्रामविशेषः भवति, रम्यपथः ग्रामः इति भवति। तत्रापि अकारः भवति अन्ते पथिन् इति शब्दस्य। द्वन्द्वसमासः तीरपथौ इति भवति, तीरः च पन्था च तीरपथौ इति। नैतत्पुरुषः अपथं, न पन्थाः इति अपथं। तत्र नकारान्तः नैतत्पुरुषः अपन्थाः इति भवति। तत्र एतदपि अस्माभिः तत्र पूर्वम् अस्माभिः चर्चितमस्ति। तत्र यः अकारः भवति तः वैकल्पिकः अकारः भवति इति वयं पूर्वं पठितवन्तः। तेन कारणेन अपथम् इत्यपि रूपमस्ति, अपन्थाः इत्यपि रूपमस्ति। एतदपि गतदिवसस्य वर्गे वयं पठितवन्तः। उत्तरपदस्य विशेषनियमाः पुनः स्मारणम्।
रात्रिशब्दः तस्य एवमस्ति, रात्रिशब्दस्य अच् प्रत्ययः भवति, अन्तः अकारान्तः भवति। पुल्लिङ्गे पश्यतु, पुल्लिङ्गं भवति, पुल्लिङ्गः भवति सर्वरात्रः, अनन्तरं पूर्वरात्रः, अपररात्रः, अर्धरात्रः, उत्तररात्रः, मध्यरात्रः, पश्चिमरात्रः, संख्यातरात्रः, पुण्यरात्रः, अतिरात्रः इति पुल्लिङ्गरूपाणि। नपुंसकलिङ्गे नवरात्रम् इति नपुंसकलिङ्गेपि भवति। तत् गतदिवसे अस्मिन् विषये वयं चर्चां कृतवन्तः, भवन्तः स्मरेयुः। तत्पुरुषसमासः, तत्र कश्चन इतोपि एकः विषयः स्मरणीयः, चर्चितः विषयः। राजन् शब्दः उत्तरपदं भवति, टच् प्रत्ययः भवति, अकारः इति भवति, शब्दः अकारान्तः भवति, टच् प्रत्ययः भवति, अथवा इकारान्तः भवति, लिङ्गः पुल्लिङ्गे भवति, अनन्तरं स्त्रीलिङ्गेपि भवति राजन् शब्दस्य। उदाहरणं देवराजः इति एकं रूपमस्ति, अतिराजी इति अपरम् एकं रूपमस्ति। अहन् इति शब्दः टच् प्रत्ययः भवति, अन्ते समासान्तप्रत्ययः, प्रयोगे अकारान्तः भवति। पुल्लिङ्गे कथं रूपं भवति? पुल्लिङ्गे सप्ताहः इति भवति तत्र। अनन्तरं कृष्णसखः इति अपरमेकम् उदाहरणं। सखी शब्दः भवति चेत् कृष्णसखः अकारान्तः भवति। ईकारान्तः स्त्रीलिङ्गः भवति चेत् अतिसखी इति रूपं भवति तत्र। नौ इति शब्दः अकारान्तः भवति, टच् प्रत्ययः भवति समासान्तः। नपुंसकलिङ्गे किं भवति? त्रिनावम् इति, त्रिनावम् इति तत्र तत्पुरुषे रूपं भवति। तदनन्तरं पुनः अर्धनावम् इत्यपि प्रयोगः भवति, तत्र उभयत्रापि टच् प्रत्ययः भवति नौ इति शब्दात्। यदा पूर्वत्र एते भवन्ति तदा समासान्तप्रत्ययाः न भवन्ति। यदा पूर्वत्र एते भवन्ति तदा समासान्तप्रत्ययाः न भवन्ति इति। तत्र कानिचन उदाहरणानि पश्यतु। अत्र यदा अत्र समासान्तप्रत्ययाः न भवन्ति, यदा सु इति भवति पूर्वं, तत्र समासान्तप्रत्ययः न भवति। पूर्वं तु अति इत्यादिकं भवति चेत् समासान्तप्रत्ययः भवति। पश्यतु, अन्यथा अदेवराजः, अतिराजी इत्यादिषु समासान्तप्रत्ययः भवति। यदि पूर्वं राजन् एतेभ्यः शब्देभ्यः सु भवति इति चिन्तयतु। अत्र पश्यतु, सुप्रत्ययः सु इति शब्दः भवति चेत् तत्र नकारान्तः इकारान्तः, नकारान्तः इकारान्तः, अति सु इत्यस्य पश्यतु, सुराजा इति भवति। सुराजा सखी शब्दः अस्ति चेत् सुसखा इति भवति तत्र। अति इति शब्दः नकारान्तः, अतिशब्दः भवति चेत् तत्र अतिराजा इत्येव भवति, तत्र टच् प्रत्ययः न भवति। अत्रापि एवमस्ति, अतिसखा इत्यत्रापि टच् प्रत्ययः न भवति। किं शब्दः यदि पूर्वं भवति नकारान्तराजन् शब्दः, किं राजः इति रूपं न भवति, अकारान्तः न भवति, किं राजा इति नकारान्त एव भवति। किं राजा, किं राजानो, किं राजानः इति भवति। किं सखा, किं सखायो, किं सखायः इति भवति। अन्यथा अतिसखः, कृष्णसखः, कृष्णसखौ, कृष्णसखाः इति वयं पठितवन्तः। परन्तु यदि पूर्वशब्दः अति भवति तर्हि अतिसखा इत्येव रूपं भवति, तत्र टच् प्रत्ययः न भवति। किं भवति चेदपि न भवति। यदा किं गौः इत्यत्र पश्यतु, नै समासः भवति। नै यदि पूर्वं भवति चेदपि राजन् शब्दस्य समासान्ते अकारान्तः भवति, टच् प्रत्ययः भवति। परन्तु नै समासे तथा नियमः नास्ति। अराजः इति न प्रयोगः भवति, अराजा इति प्रयोगः भवति। नकारान्तः पुल्लिङ्गः अराजा इति भवति। अराजा देशः, यत्र यस्मिन् देशे राजा नास्ति तर्हि अराजा देशः इति भवति। अराजः देशः इति प्रयोगः न भवति। एवमेव इकारान्तशब्देपि एवं भवति। असखा, असखा इति भवति।
नकारान्ते भवन्तः जानन्ति वैकल्पिकम् अस्ति तत्र अपन्थाः इत्यपि रूपं भवति अकारान्तः अपथम् इत्यपि रूपं भवति कानिचन उदाहरणानि इतोपि सन्ति तत्र पश्यतु तत्र के शब्दाः बहुव्रीहि समासे एवमस्ति बहुव्रीहि समासस्य केचन विशेषविषयाः यदा शब्दः धर्मशब्दः उत्तरपदं भवति प्रत्ययः भवति तत्र अनिच् इति प्रत्ययः भवति अन् इति अवशिष्यते अन्तः नकारान्तः भवति एतदपि अस्माभिः दृष्टं पश्यतु अन्तिमशब्दः धर्मशब्दः तर्हि धर्मन् इति भवति नकारान्तशब्दः भवति धर्मन् दृष्टधर्मा दृष्टधर्माणौ दृष्टधर्माणः इति सिद्धरूपं भवति तस्य दृष्टः धर्मः येन सः इति दृष्टधर्म धर्मशब्द एवमेवं तत्र एवं इच् प्रत्ययः भवति यदा दण्डादण्डी दण्डादण्डी इति कर्मव्यतिपहार बहुव्रीहि दण्डादण्डी इति भवति धनुस् इति शब्दः तस्यापि अन्ते अनङ् भवति अन् इति भवति नकारान्तः भवति गाण्डीव धन्वा तत्र धनुस् इति शब्दः गाण्डीव धनुस् यस्य सः गाण्डीव धन्वा अर्जुनः जाया इत्यत्र नि इति भवति प्रत्ययः नि इति अवशिष्यते इकारान्तः भवति वयं जानीमः तत्पूर्वं दृष्टवन्तः कौसल्या जानीहि इति रूपं भवति कौसल्या जानीहि इति दशरथः गन्धः इति शब्दः गन्धशब्दस्य इत् इति भवति अन्ते इकारः भवति इकारान्तः भवति उद्गतः गन्धः एतानि उदाहरणानि सर्वाणि अस्माभिः पूर्वं दृष्टानि सन्ति उद्गन्धिः सुगन्धिः सुरभिगन्धिः घृतगन्धिः मत्स्यगन्धिः इत्यादि उदाहरणानि तत्र सर्वत्र इकारान्तः भवति पादशब्दस्य विषये वयं जानीमः पादशब्दस्य लोपः अन्तिमवर्णस्य लोपः भवति दकारान्तः भवति अन्तिम अकारस्य लोपः भवति अन्तिम अकारस्य लोपः भवति चेत् तत्र दकारान्तः भवति द्वौ पादौ यस्य सः द्विपात् इति भवति अपरम् इतोपि केचन विषयाः स्मर्तव्याः पादशब्दः तत्र अभवत् तत्रापि लोपः भवति पादशब्दस्य अपरम् एकम् अस्ति पादशब्दस्य लोपः दकारान्तः सुपात् ईकारान्तः उकारान्तः ऋकारान्तः इदानीमेव वयं दृष्टवन्तः कप्पु प्रत्ययः भवति तीर्णनदीकः दृष्टवधूकः नदीमातृकः शिष्टाः अन्ये शब्दाः कप्पु प्रत्ययः कठोरचेतस्कः कठोरचेताः अकारान्तः अतीतविद्यः अतीतविद्याकाः अतीतविद्याकः चित्रम् एतद् इदानीमेव अस्माभिः चर्चितविषयाः एवं केचन नियमाः अत्रापि सन्ति एतदपि दृष्ट्वा वयं समापयामः एतद् इदानीमेव चर्चितविषयाः चवर्गान्तः दकारान्तः षकारान्तः हकारान्तः एतेषां नपुंसकलिङ्गे भवति वाक्त्वचं सप्तद्विपदम् अनन्तरं वाक्त्विषम् अनन्तरं छत्रोपानहम् अन्तिमं तत्र अकारान्तः अविभावसमासस्य अकारान्तः अन्तः अकारान्तः नपुंसकलिङ्ग उपकृष्णम् अकारान्तः अव्ययं वा उपशालम् एवमेव इकारान्तस्य यथाशक्ति ईकारान्तस्य आकन्याकुमारी उकारान्तस्य निर्वस्तु ऊकारान्तस्य प्रतिवधु ओकारान्तस्य उपगु ऋकारान्तस्य प्रतिकार्यकर्तृ ऋकारान्तस्य अन्नन्तस्य अध्यात्मम् इति अस्ति एतावत् उत्तरपदस्य विशेष स्मर्तव्याः विषयाः सन्ति एतावत्पर्यन्तम् अस्माकं तत्र सामान्यतः तृतीयप्रकरणे एतावत्पर्यन्तं विषयः अस्ति चतुर्थप्रकरणं नाम समासभेदविस्तरः इति भवति तत्र एकैकं शब्दं स्वीकृत्य तत्र समासः कथं भवेत् इति वयं तद् अग्रिमसप्ताहे अग्रिमशनिवासरे वयं पश्यामः इदानीं वयम् अत्र तिष्ठामः
वाक्त्वचम् इत्युक्ते अर्थः किं महोदय? किमिति? वाक्त्वचम् वाक् वाक् च ट्विट् च। अर्थः किं भवति तत्र? वाक् च ट्विट् च। वाक् इति वाक्वाणी, ट्विट् इति प्रकाशः। एतद्वयं वाक् अपि प्रकाशः च, वाक् च प्रकाशः। ट्विट् त्विषौ तिषः, षकारान्तशब्दः त्विष् इत्यस्य दीप्तिः इत्यर्थः। त्विष् शब्दस्य दीप्तिः इत्यर्थः। एवम्। अस्तु, वयं तत्र शान्तिमन्त्रेण समापयामः। कृष्णमहोदय भवान्। हरि ओम्। शान्तिमन्त्रम्। अस्तु महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।